Sri Pratap Chandra Sadangi, Honorable Minister. अध्यक्ष महोदय, हम संस्कृतेन वक्तुम् इच्छामि, अनुमति मिलिष्यति वा? बहुत बहुत धन्यवाद। अद्य यत् विधेयकः केन्द्रीय संस्कृत विश्वविद्यालयस्य प्रतिष्ठार्थं तद् विधेयकानां समर्थनेन अहं किञ्चित् वक्तुम् इच्छामि। वास्तविकतया संस्कृत अस्माकं राष्ट्रस्य प्राण भवति। संस्कृतं विना भारतस्य कल्पनामपि असम्भवम्। माननीय कानी मोझी महोदयानां प्रति मम मनसि बहु श्रद्धा अस्ति। सा तु अत्यंत वरिष्ठ सांसद, परन्तु संस्कृतं तमिल मध्ये किञ्चिदपि विवादं नास्ति। अहं ज्ञातुं न पारयामि किमर्थं तेषां मध्ये असन्तोषं जातम्। संस्कृत भवति न केवल भारतस्य समग्र विश्वस्य भाषाणां जननी। अस्माकं लाटिन ग्रीक आंग्लो भाषा अपि संस्कृत संभवा। उड़िया भाषा तो संस्कृतस्य निकटतम भाषा, परन्तु लाटिन ग्रीक अस्माकं संस्कृत भाषायां वयं मातुः शब्दानां प्रयोगं कुर्मः। माता मातर मातर शब्दतः माटर माटर ग्रीक लाटिन मध्ये भूत्वा मादर शब्दस्य आविर्भावः भवति। तथैव वयं पीतर शब्द प्रयोगं कुर्मः फादर निमित्तं पीतर शब्द, परन्तु आंग्ल भाषाया ध्वनि विज्ञान अत्यन्तम् अपूर्णं। ते त उच्चारणं कर्तुं न पारयन्ति, टी वर्णेन ते ट उच्चारणं कुर्वन्ति। पीतर शब्दस्य ते पीटर रूपेण प्रयोगं कृतवन्तः। 50 वर्षात् पूर्वम् आंग्लो साहित्ये वयं पीटर शब्दानां बहुल प्रचलनं दृष्टवन्तः। पीटर माध्यमेन लाटिन ग्रीक मध्ये पाटर पीटर भूत्वा आंग्ल भाषायाम् अपि कतिचित् पद्य साहित्ये पीटर शब्दस्य प्रचलनम् आसीत्। इदानीं फादर ते कथयन्ति। तथैव भ्रातर शब्दतः ब्रदर, द्वितर शब्दतः डटर, पथ शब्दतः पाथ, पंच शब्दतः पंच, मानव शब्दतः मैन, गौ शब्दतः काउ, नाम शब्दतः नेम। तथैव सहस्राधिक संस्कृत आंग्लो शब्दाः साक्षात् संस्कृत साहित्यतः आगच्छन्ति। संस्कृतस्य प्राचीनता विषये कापि विवादं नास्ति। इदानीं संस्कृतस्य सर्वाधिक प्रामाणिक व्याकरणं भवति पाणिनि व्याकरणं। पाणिनि व्याकरणे बहुविध पूर्व व्याकरणानाम् उदाहरणम् अस्ति। अतः पाणिनि व्याकरण आदि व्याकरण न भवति, परन्तु वेदानाम् अध्ययन निमित्तं पाणिनि महोदयानाम् अष्टाध्यायी पठन अत्यन्त अपरिहार्य। यथा अस्माकं वेदाङ्गते कथयन्ति कल्प निरुक्त छन्द ज्योतिष शिक्षा व्याकरण, तथैव पाणिनि व्याकरणस्य अध्ययनम् अत्यन्तम् आवश्यकम्। परन्तु लोकव्यवहारार्थ पाणिनि व्याकरणस्य आवश्यकता किञ्चिदपि नास्ति। विना व्याकरणमपि वयं सम्भाषणं कर्तुं पारयामः। अहमपि आनुष्ठानिकरूपेण किञ्चित् महाविद्यालये संस्कृतं न पठितवान्, परन्तु यदि वयं द्रक्ष्यामः तर्हि पाणिनि व्याकरणस्य आविर्भावकालः भवति प्रायतः 1400 BC, अर्थात् 350 वर्षात् पूर्वं पाणिनि व्याकरणस्य आविर्भावः। इतः पूर्वं बहु व्याकरणाः सन्ति, पाणिनि तेषाम् उदाहरणमपि दास्यन्ति, परन्तु व्याकरणानां पूर्वभाषाणाम् आविर्भावः भवति। प्रथमतया भाषा, तदुपरि व्याकरणम्, अर्थात् ग्रामर फॉलोज द लैंग्वेज। संस्कृत भाषा अत्यंत प्राचीन भाषा। तमिल भाषाया संस्कृत भाषानां सह बहु सामंजस्य भवति। समग्र भारतीय भाषा, समग्र विश्व भाषा, राशियन, लाटिन, ग्रीक भाषानां जननी भवति संस्कृत भाषा। अस्माकं कृते गर्वस्य गौरवस्य कारणं। परन्तु जनाः कथयन्ति संस्कृत पठित्वा किं करिष्यामः, किम् उदरपोषणं भविष्यति वा, उद्योगं मिलिष्यति वा, अर्थोपार्जनं भविष्यति वा, किम् आंग्लो भाषा पठित्वा उदरपोषणस्य ग्यारण्टी अस्ति वा, विज्ञान पठित्वा उदरस्य ग्यारण्टी अस्ति वा? उदरपोषणं मानवनिमित्तम् अत्यन्त अपरिहार्यम्, आवश्यकम्, परन्तु मानवजीवनस्य ध्येयः कदापि भवितुं न पारयति। पशु उदर आश्रित जीवन भवति पशूनां, मानवस्य जीवन भवति एक महत्तर चेतनायाः अभिव्यक्ति निमित्तं मानव जीवनस्य आविर्भावः भवति। अतः यदि वयं संस्कृत पठामः तर्हि संस्कृत माध्यमेन उदरपोषणस्य ग्यारण्टी अस्ति। यदि वास्तुशास्त्र पठामः, इदानीम् अस्माकं देशात् कतिपय जनाः गत्वा विदेशे लक्ष रूप्यकाणि उपार्जनं कुर्वन्ति, देशे च कुर्वन्ति। यदि योगशास्त्र अध्ययनं कुर्मः सम्यक् रूपेण तर्हि देशे विदेशे च बहुधनोपार्जनं कर्तुं पारयामः। यदि आयुर्वेद पठामः, यदि उद्योगं मिलिष्यति अथवा आत्मनियुक्ति कर्तुं पारयामः, फार्मसी निर्माय। यदि कर्मकाण्ड पठामः तर्हि विदेशे प्रवासी भारतीयानाम् आवश्यकता पूर्ति निमित्तं ते निरन्तरक्रन्दनं कुर्वन्ति, बहुधनोपार्जनं कर्तुं पारयामः। साहित्य व्याकरणादि पठित्वा अस्माकं देशे विद्यालये, महाविद्यालये, विश्वविद्यालये तु उद्योगं मिलितुं पारयति।
परंतु संस्कृत माध्यमेन जीवनस्य मूल्यबोधानां प्रचारं कर्तुं पारयामः, स्वकीय अनुभूति अपि भवितुं पारयामः। यदि पश्यतु, संस्कृत साहित्ये अस्ति माता भूमिः पुत्रं पृथिव्या शय्यात्याग समये भूमाता प्रति कृतज्ञता ज्ञापयित्वा भूमिस्पर्शं कृत्वा पंचमे वयं कथयामः माता भूमिः पुत्रं पृथिव्याः समुद्र वसने देवी पर्वत स्तनमंडले विष्णुपत्नी नमस्तुभ्यं पाद स्पर्शं क्षमस्व मे। श्री रामचंद्रेण उक्तम अपि स्वर्णमयी लंका नमे लक्ष्मण रोचते जननीं जन्मभूमिश्च स्वर्गादपि गरीयसी। तर्हि मातृभक्ति देशभक्ति संस्कृत साहित्ये अस्ति। गुरुभक्ति अपि गुरु ब्रह्मा गुरु विष्णु अस्ति। मातृदेवो भव पितृदेवो भव अतिथिदेवो भव आचार्यदेवो अस्माकं वेदाः कथयन्ति। तथैव गावो विश्वस्य मातरः कथयति संस्कृतभाषा। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामया ईश्वरः सर्वभूतानां हृदयेऽर्जुन तिष्ठति। अर्थात मानवीय मूल्यबोधानां भण्डारः भवति अस्माकं संस्कृत साहित्ये। यदि वयं कथयामः सर्वाधिक विज्ञानसम्मता भाषारूपेण संस्कृत इदानीं विश्वविदितम्। अस्माकम् उत्कलप्रदेशे एक उच्चशिक्षा सचिव महोदयानां सह एक वारं बहु तर्कः सञ्जातः। संस्कृतं निर्वाचन निमित्तं सः एक निर्णयं कृतवन्तः। तदैव बहु संस्कृत अध्यापकाः मत्कृते कथितवन्तः। अहम् आगत्य तत्र गयम्। सः कथयति संस्कृत भाषा प्राचीन भाषा कथम् आधुनिक भाषा भविष्यति। अहं कथितवान् ब्रजेन्द्रनाथ शील महोदयेन एक पुस्तकेन लिखितम् इण्डिया इज एवर एजिंग बट नेवर ओल्ड। तथैव संस्कृत सर्वाधिक प्राचीन भाषा भूत्वापि इदानीम् अनंत तारुण्यस्य अक्षय तेजसा हिमाद्रिवत् विद्यमानमस्ति। सा नित्य नवीना सा सर्वाधिक प्राचीना। संस्कृत वृद्धा भवितुं न पारयति यथा अस्माकं हिमालय कदापि वृद्धा भवितुं न पारयति। नित्य तारुण्यस्य अनंत तेजसा विद्यमानमस्ति। अहं कथयति आधुनिक भाषाणां कापि वैशिष्ट्यं अस्ति। अहं कथयामि किं वैशिष्ट्यं? सः कथयति विज्ञानसम्मता भाषा। अहं कथयामि कृपया लिखतु GHOTI किं भविष्यति? सः कथयति घोटी भविष्यति। अहं कथयामि अहं राफ् अहं फिश इत्यादि कथयामि। Honorable Minister will discuss about the language separately. सर निमेषद्वयं। सर इदानीं विदेशे संस्कृतस्य समादरः बहु भवति। अस्माकं देशे जनाः संस्कृतेन सम्भाषणं कर्तुं न पारयन्ति। भारत संस्कृतस्य जन्मस्थानं सर अस्माकं वेदोपनिषदादि अस्माकं सर व्यासदेवेन वेदानां संकलनं कृतवन्तः। वेद रचितग्रन्थः न भवति। वेद श्रुत्वा गुरु परंपरा क्रमेण वेद श्रुतिरूपेण प्रचलितम् आसीत्। वेदस्य आविर्भावकाल कोऽपि कथितुं न पारयति प्रामाणिकतापूर्वकं। व्यासदेव 5,000 वर्ष पूर्वं चिन्तितवान् कि जनानां श्रुतिशक्ति इदानीं ह्रासः भवति। तर्हि लिपिरूपेण देवनागरी लिपि माध्यमेन स लिखितवन्तः। वेदानाम् एडिटर भवति। ऋषय मन्त्रद्रष्टारं न तु वेदस्य कारणं न कश्चित् वेदकर्तारं वेद स्मर्ता चतुर्मुखं सर्वमेव संस्कृतेन। 18 पुराणादि संस्कृतेन लिखितं। पंचदशी भवतु विवेकचूडामणि भवतु मोहमुद्गर भवतु संख्यकारिका भवतु षड्दर्शन संग्रह भवतु सिद्धान्तदर्पणः भवतु सर्वमेव संस्कृतेन। सर किम् एतानि सर्वाणि शास्त्राणि त्यक्त्वा भारतस्य कल्पना वयं कर्तुं पारयामः वा? संस्कृतं विना अस्माकम् आत्मपरिचितिः अपि ज्ञातुं न पारयामः। संस्कृत विश्वविद्यालय माध्यमेन एक ऐतिहासिक कार्यं भवति। नरेन्द्र मोदी अस्माकं यशस्वी प्रधानमन्त्रिणां केन्द्रीय विश्वविद्यालय मानव सम्बल विकास मंत्री महोदयानां कृते अहं धन्यवादः दातुं भाषामपि न प्राप्तवान्। सर निमेषद्वयं। सर संस्कृतस्य अधोगति कारण संस्कृतस्य अनादर कारणात् भारतस्य अधोगति अभवत्। अतः संस्कृतस्य समादर माध्यमेन राष्ट्रस्य पुनरभ्युत्थानं भविष्यति। सर एक अस्माकं पूर्वतन प्रधानमन्त्री विदेशे गत्वा कथयति इदानीं स मूर्त स कथितवान् अस्माकं न कोऽपि संस्कृति अस्माकं मिलिजुली संस्कृति अस्माकं न कोऽपि राष्ट्र अस्माकं राष्ट्रसङ्घ अस्माकं न कोऽपि देश अस्माकम् उपमहादेश। सर भारत इतिहासस्य निष्पक्ष विश्लेषणं कृत्वा एतत् तर्कस्य असारता वयं ज्ञातुं पारयामः। सर उडिया बिहारी बेंगाली तमिल तेलुगु सर्वे मिलित्वा एक महान् राष्ट्रस्य सङ्गीतगानं कुर्वन्ति। संस्कृतस्य ध्वनि तरंग माध्यमेन वातावरणं शुद्धं भवति। मनसि प्रफुल्लता आगच्छति। विविध रोगाणाम् उपशमनं भवति। एतत्तु विज्ञानसिद्ध सत्यं भवति। सर यथा एक वृक्षस्य शाखा प्रशाखादि फलपुष्प सर्व बाह्यदृष्ट्या भिन्न दृश्यते परन्तु समान खाद्यसार जीवन समग्र वृक्षस्य सर्वांग पुष्टं करोति। तथैव तथैव सर थैंक यू धन्यवाद। तथैव सर निमेषद्वयं। मंत्री जी सर उत्कल देश से आते हैं जहां 2 विभूतियों के बारे में काफी चर्चा होती है।
सर निमेषद्वयं सर तथैव तथैव सर संस्कृतभाषा समग्र सहस्राधिक सर संस्कृतभाषा सहस्राधिक भारतीयभाषाणां जननी भवति सर ते कथयन्ति संस्कृतवाला सर सचिव महोदयेन मत्कृते कथितवान् जे संस्कृतभाषा इलास्टिक लैंग्वेज न भवति। अहम् एक उदाहरणं दास्यामि सर आंग्लो भाषा यदि वयं कथयामि रामो इज गोइंग होम बाय रोड सर संस्कृतभाषा किं भविष्यति रामो मार्गेण गृहं गच्छति सर आंग्लो भाषा माध्यमेन किं भाषानं एक वाक्यस्य पुनर्गठनं कर्तुं पारयामः वा न कर्तुं पारयामः केवल राम इज गोइंग होम बाय रोड परन्तु संस्कृतभाषायां 24 प्रकारेण वाक्यगठनं कर्तुं पारयामि रामो मार्गेण गृहं गच्छति रामो गच्छति गृहं मार्गेण गृहं रामो गच्छति मार्गेण मार्गेण रामो गृहं गच्छति 24 सर्वमेव समस्त वाक्य व्याकरणदृष्ट्या शुद्धं सर पृच्छतु समस्त वाक्य व्याकरणदृष्ट्या शुद्धं सर ईदृशी नमनीय भाषा सुंदरा भाषा मधुरा भाषा लालित्यमयी भाषा संगीतमयी भाषा ध्वनि विज्ञान समन्वित भाषा अत्यंत मार्जित संस्कारित भाषा सर विनम्रता पूर्वक निवेदन करिए मैं सर स्वामी विवेकानंद सर एक वाक्य इंडियन लैंग्वेज सर इट्स नॉट एंग्लो लैंग्वेज दैट्स व्हाट ही इज सेइंग स्वामी विवेकानंद ऑफ इंडियन लैंग्वेज सर स्वामी विवेकानंद कथयति संस्कृत प्रेस्टीज इन इंडिया संस्कृत भारते गौरवस्य विषय परंतु इदानीं प्रमाणितं संस्कृते समग्र विश्वे गौरवस्य विषय स कथयति वेदेषु श्रूयते आशिष्टो दृढिष्टो बलिष्ठो मेधावी अर्थात् दृढ़ बलवान बुद्धिमान उत्साहयुक्त नर एव ईश्वरं प्रतिगन्तुं समर्थो भवति भावी जीवनं निश्चेतुम् अयमेव कालः अतोऽहं ब्रवीमि अस्यामेव उत्फुल्लायां युवावस्थायां नवोत्साहभरिते काले कार्यं कुरुत यतः यत् पुष्पमानवमृदितं प्रत्यग्रोपहृतम् अशुष्कं च तदेव भगवतः परमेश्वरस्य चरणः समर्प्यते तु तदेव स्वीकरोतु अतः आगच्छन्तु सर्वे मिलित्वा दलगत राजनीति ऊर्ध्वं गत्वा राष्ट्रीय एकात्मता निमित्त संस्कृत विश्वविद्यालयस्य प्रतिष्ठा निमित्तं समर्थनं ज्ञापयाम भारते इतिहासस्य नवनिर्माणं करिष्यामि इति कथित्वा विरमामि। जयतु संस्कृतं जयतु भारतम्। दो संस्कृत विद्वान उत्कल देश से जहां हमारे प्रताप षडंगी ऑनरेबल मिनिस्टर इज हेल्स फ्रॉम वो है जयदेव।